सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द नारायण अखिल गुरो भगवन्नमस्ते 97வது दशकम् उत्तम भक्ति प्रार्थना वर्णनम् முதல் श्लोकम् त्रैगुण्यादि भिन्न रूपम् भवति हि भुवने हीनमद्योत्तमं यद् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहार भेदाः त्वक्षेत्रत्वन्निषेवादितु यदिह पुनः त्वत्परं तत्तु सर्वं प्राहुर्नैगुण्यनिष्ठं तदनु भजनतो मंशु सिद्धो भवेयम्। இரண்டாவது श्लोकम् त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्त्यै सेव्यमानान् अपि चरितचरान् आश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादीष्वपि च सममतिः मुच्यमानावमान स्पर्धासूयादिदोषः सततमखिल भूतेषु सम्पूजये त्वाम्। மூன்றாவது श्लोकम् त्वद्भावो यावदेषु स्फुरति न विशदम् तावदेवं ह्युपास्तिम् कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयम् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम्। நான்காவது श्लोकम् तं चैनं भक्तियोगं द्रटयितु मयि मे साध्यमारोग्यमायु दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धम् मार्कण्डेयो हि पूर्वं गणकनिगदित द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव भटनिवहैः द्रावयामास मृत्युम्। ஐந்தாவது श्लोकम् मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्पर पुष्पभद्रा तीरे निन्ये तपस्यन् अतुलसुकरतिः षट्तु मन्वन्तराणि देवेन्द्र सप्तमस्तं सुरयुवति मरुन्मन्मतैर्मोहयिष्यन् योगोष्मप्लुष्यमानैः न तु पुनरशक त्वञ्जनं निर्जयेत्कः। आरावद् श्लोकम् प्रीत्या नारायणाख्यः त्वमथ नरसखः प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानः स तु विविधवरैः लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवृणोद् भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञः तदपि मृगयते नूनमाश्चर्यहेतोः। ఏడవది श्लोकम् या ते त्वय्याशु वाता कुलजलदगल तोयपूर्णातिघूर्णः स
सप्तार्णो राशिमग्ने जगति सतु जले सम्भ्रमन् वर्षकोटिः दीनप्रैक्षिष्टदूरे वटदलशयनम् कञ्चिदाश्चर्यबालम् त्वामेव श्यामलाङ्गम् वदन सरसिजन् यस्तपादाङ्गुलीकम्। 8వ శ్లోకం. दृष्ट्वा त्वां हृष्टरोमा त्वरितमभिगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलम् दृष्टवान् विष्टपौघम् भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदादाश्लेष्टुकामः त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत्। 9వ శ్లోకం. गौर्या सार्धं तदग्रे पुरभिदथ गतः त्वत्प्रिय प्रेक्षणार्थी सिद्धानेवास्य दत्त्वा स्वयमयमजरा मृत्युतादीन् गतोऽभूत्। एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रयात्मकस्त्वं ननु सकलनियन्तेति सुव्यक्तमासीत्। 10వ శ్లోకం. त्रयंशेऽस्मिन् सत्यलोके विधिहरिपुरभिन् मन्दिरान्यूर्ध्वमूर्ध्वम् तेभ्योऽप्यूर्ध्वम् तु माया विकृति विरहितो भाति वैकुण्ठलोकः। तत्र त्वम् कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात्। ओम सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्दा गोविन्दा नारायणाखिल गुरो भगवन् नमस्ते।